गतसप्ताहे अस्माभिः लघु वासुदेव मननाख्यस्य ग्रन्थस्य पाठः आरब्धः। तत्र उत्तरार्धभागः अवशिष्टः अस्ति इत्युक्ते षष्ठे वर्णकेपि उत्तरार्धभागः अवशिष्टः अस्ति। तम् उत्तरार्धभागं यथा कालम् अद्य वयं पश्यामः। सर्वतन्त्रस्वतन्त्राय सदात्माद्वैतवेदिने श्रीमते शङ्करार्याय वेदान्तगुरवे नमः। पूर्वतन सप्ताहे कक्षायां इदम् अत्र उक्तं, सर्वेषां कारणं भवति अज्ञानम्, अज्ञाने नष्टे सति तत् कार्याणि सर्वाण्यपि क्रमेण तत्र लीनानि भवन्ति इति उक्तं। तर्हि अज्ञाननाशाय इव सर्वथा सर्वैः यत्नः कर्तव्यः, न अन्यः मार्गः अन्वेषणीयः। केवलम् अज्ञाने नष्टे एव आत्मज्ञानं भवितुमर्हति, नान्यः पन्थाः अत्र भवितुमर्हति इति कृत्वा अज्ञाननाशाय एव यत्नः कर्तव्यः इति पूर्वतनपाठान्ते उपसंहारः कृतः। इतः परमग्रे अत्र किञ्चित् प्रश्नपूर्वकमेव आरभ्यते प्रकरणमिदम्। कथम् आरभ्यते इत्युक्ते आदौ किञ्चित् वक्ष्यामि, अनन्तरं वयं यथा पङ्क्ति तत्र पठामः। लोके कर्मणां द्वैविध्यं सर्वैः अभ्युपगम्यते, पुण्यं कर्म पापं कर्म इति, तत्र अथवा वैदिकं कर्म लौकिकं कर्म इति वा, अथवा तत्र उपभेदाः अपि सन्ति, काम्यं कर्म प्रायश्चित्तं कर्म इत्यादि उपभेदाः अपि सन्ति। तत्र अत्यन्तं निषिद्धं कर्म क्रियते चेदपि महापातकानि इति यानि अत्र उच्यन्ते तेषामपि प्रायश्चित्तादिद्वारा नाशः भवितुमर्हति, इत्युक्ते क्षयः भवितुमर्हति। तर्हि इदम् अज्ञानं तादृशम् इत्युक्ते महापातकतुल्यमस्ति चेत् अथवा भवितुमर्हति चेत् कैश्चित् कर्मभिः अज्ञानस्य नाशः भवितुं नार्हति वा? आत्मज्ञानार्थमेव यत्नः कर्तव्यो वा? आहोस्वित् कर्मभिरपि अज्ञानस्य नाशः भवितुमर्हति वा इति अत्र प्रश्नः उद्भाव्यते। तत्र एषा पङ्क्तिरस्ति, ननु ब्रह्महत्यादि महापातकान्यपि, इत्युक्ते पञ्चमहापातकानि इति अत्यन्तं प्रसिद्धानि, अत्र ब्रह्महत्या इति केवलम् उपलक्षितं, यानि वर्तन्ते तानि सर्वाण्यपि अत्रैव योजनीयानि, इत्युक्ते अत्यन्तं दुष्टं कर्मापि अत्र योजनीयम्। उदाहरणार्थं वेदनिन्दको वा, यज्ञनिन्दको वा, अथवा ब्रह्महत्यां यः करोति सः वा, अथवा गोहननं करोति सः, एते सर्वेपि अत्र निन्दितकर्माणः भवन्ति। ब्रह्महत्यादि महापातकान्यपि प्रायश्चित्तरूप सत्कर्मभिः निःशेषं नश्यन्ति। इदम् अस्माकं कृते बहु प्रसिद्धं, यत्किञ्चित् दुष्टं क्रियते प्रायश्चित्तेन तस्य निःशेषं लयः भविष्यति, पुनः निन्दितकर्मणां लेशः भवितुं नार्हति इति लोके प्रसिद्धं। तर्हि तादृशकर्मशक्त्या, इत्युक्ते प्रायश्चित्तादि सत्कर्मशक्त्या अल्पं मिथ्याभूतम् इदम् अज्ञानं किमिति न गच्छेत्? तर्हि सत्कर्मभिरेव अज्ञानस्य नाशः भवितुं नार्हति वा? अज्ञानस्य नाशनसामर्थ्यं सत्कर्मणां नास्ति वा? आत्मज्ञानार्थमेव अत्र यतनीयं वा? आत्मज्ञानमेव शरणीकर्तव्यं वा इति अत्र प्रश्नः कृतः। तत्र उच्यते, कर्मणः अज्ञानस्य च विरोधो नास्ति। सर्वदा लोके इदं दृष्टं खलु, तमसः नाशं करोति तद्विरोधि प्रकाशः। एवमेव अत्रापि उभयोः विरुद्धस्वभावः अस्ति चेदेव एकः अन्यं निवारयति, उभयोः समानधर्मत्वे परस्परं निवारणं कर्तुं न शक्नुवन्ति, इत्युक्ते निवारकभावः भवितुं नार्हति। तर्हि अत्रापि अज्ञानं पुनश्च कर्म उभयोः एकमेव अधिकरणमस्ति, तच्च मूलाज्ञानं। तर्हि वस्तुगत्या यदि लौकिक्या परिभाषया वक्तव्यं तर्हि उभावपि सहोदरौ, तर्हि मिथः विरोध एव नास्ति। तर्हि उभाभ्याम् अथवा उभयोः मध्ये एकस्य निवारकत्वम् अन्यस्य निवार्यत्वं कथं भवितुम् अर्हति? अतः यत्र विरुद्धस्वभावः तत्रैव एकः अन्यम् अपवारयति इति लोके प्रसिद्धम्। तर्हि कर्म अनन्तरम् अज्ञानम् उभयोर्मध्ये यदि विरोधेव नास्ति तर्हि तत् कर्म अज्ञानं दूरीकर्तुं कथं क्षमं भवति? तर्हि न भवति इत्यर्थः। तर्हि कर्मणां तादृशं सामर्थ्यं नास्ति यत्र अज्ञानस्य निवारणं स्यात्।
वस्तुगत्या तत्र मुंडकोपनिषदं सर्वं पश्यामश्चेत् अथवा वेदांतं पश्यामश्चेत् तत्र तु स्पष्टं श्रूयते इदं ज्योतिष्टोमादि यत् कर्म तत् अज्ञानजन्यं। तर्हि जन्यस्य कर्मणः स्वजनकस्यैव नाशन इत्युक्ते स्वजनकस्यैव नाशनसामर्थ्यं भवितुम् अर्हति वा? लोके तु न तन्न दृष्टं, कदापि घटः मृदं नाशयति इति लोके व्यवहारो नास्ति। तर्हि कर्माण्यपि अज्ञानं नाशयितुं न क्षमाणि सन्ति इति कृत्वा अत्र कर्मभिः अज्ञाननाशनं नाशनसामर्थ्यम् अथवा नाशनयोग्यत्वं वा कर्मभिः इत्युक्तं कर्मणा कर्मणां नाशनसामर्थ्यं सर्वथा नास्ति इत्येव अत्र द्रष्टव्यं भवति। तथा च पङ्क्तिः कर्मणः अज्ञानस्य च, अत्र कर्म इत्युक्ते सत्कर्मैव ग्राह्यं भवति, सत्कर्मणाम् अनन्तरम् अज्ञानस्य च परस्परं विरोधो नास्ति। कर्म अज्ञानं वर्धयति, पश्यतु कर्मणा अज्ञानस्य वर्धनं भवति। कथं वर्धनं भवति इत्यपि कदाचित् पूर्वतनपाठेषु अथवा पूर्वतन वर्णकेषु दृष्टं स्यात्। यावता अज्ञानं तावत् कर्माधिक्यं भवति, अनन्तरं कर्मणां फलोपभोगार्थं पुनः जनिः, पुनः मरणं, पुनः जनिः इत्येवं चलति। तर्हि अज्ञानं किं करोति? कर्म वर्धयति न तु नाशयति। यथा अमावास्यान्धकारं मेघावरणं वर्धयति, अमावास्यायां गाढं तमः भवति, तस्मिन्नेव काले यदि मेघावरणं भवति इत्युक्ते मेघाः यदि आकाशं गगनम् आच्छादनं कुर्वन्ति तर्हि इतोपि गाढान्धकारो भवति, न तु तत्र प्रकाशस्य अल्पोप्यवसरः अस्ति। एवं मिथः विरुद्धस्वभावयुक्तानामेव परस्परं किं भवति? निवार्यनिवारकभावो भावः भवितुम् अर्हति, न तु साधर्माणाम् अथवा सधर्माणाम् अथवा एवं सम्यक् सधर्मकानां किं न भवति? परस्परं निवार्यनिवारकभावः भवितुं नार्हति। तथा च पङ्क्तिः यथा अमावास्यायां विद्यमानम् अन्धकारं मेघावरणं न किं करोति? न नाशयति, अपि तु वर्धयति। तथैव कर्म अज्ञानं वर्धयति न तु निवर्तयति। मिथः विरुद्ध इदं पुनः पुनः वच्मि, अतः बुद्धौ सम्यक् स्थाप्यताम् अत्र। परस्परं विरुद्धस्वभावः अस्ति चेदेव एकः अन्यम् अपनोतुं यत्नं करोति, यत्र साधर्म्यं भवति तत्र अयं भावः भवितुं नार्हति। तथा च अग्रे तम् अन्धकारं यथा सूर्यो निवारयति अथवा निवर्तयति तथा अज्ञानं ज्ञानमेव निवर्तयेत् न तु कर्म। तर्हि तमसः विरुद्धस्वभावको वर्तते सूर्यः, तर्हि सूर्ये आगते अज्ञानं अथवा अन्धकारः निवर्तितो भवति। तद्वदत्र सूर्यस्थाने आत्मज्ञानमस्ति, आत्मज्ञाने जाते एव अज्ञानरूप अन्धकारः निवर्तितो भवति, न तु कर्मभिः अज्ञानस्य नाशः भवितुम् अर्हति इति अत्र सिद्धान्तः उपस्थापितः। तथा च अग्रे इतः परं कर्मणाम् अत्र विचारः क्रियते, पूर्वोक्तस्यैव विषये इतः परम् इतोपि विशदीकरणं क्रियते, कथं क्रियते इति पश्यामः। ननु त्रिविधकरणजन्यं कर्म, त्रिविधकरणम् इत्युक्ते बहु प्रसिद्धं भवत् प्रायः सर्वैः अत्र ज्ञायते। त्रिविधकरणजन्यम् इत्युक्ते कायिकं वाचिकं मानसिकं च कर्म त्रिविधं भवति। करणं किमर्थम् उच्यते इत्युक्ते तस्मिन्नेव तेनैव उत्पद्यते इति कृत्वा, कायेन कर्म क्रियते, मनसा कर्म क्रियते, वचसा कर्म क्रियते इति कृत्वा त्रिविधकरणजन्यं हि कर्म। अत्र कदाचिदिदं कर्मणः स्वरूपलक्षणं भवितुमर्हति। तथा च त्रिविधकरणजन्यं कर्म हि ज्ञानस्यापि अन्तःकरणजन्यवृत्तित्वेन कर्मत्वात् तत् कथम् अज्ञानं नाशयेत्? अयं प्रश्नः अत्यन्तम् उचितः अस्ति, अहं वक्ष्यामि अत्र। प्रश्नस्य हृदयं किम् इति वदामि। इदानीम् आत्मज्ञानं कथम् उत्पद्यते इत्युक्ते वयं वदामः अन्तःकरणवृत्त्या अखण्डाकारवृत्त्या आत्मज्ञानम् उत्पद्यते। तर्हि सा वृत्तिः क्व वर्तते, क्व उत्पद्यते इत्युक्ते मनसि एव उत्पद्यते। तथा च अज्ञानं कुत्र अस्ति? तदपि मनसि एव अस्ति उपाधित्वात्। तर्हि उभयोः सामानाधिकरण्यात् परस्परं विरुद्धस्वभावः कथं भवितुम् अर्हति? अज्ञानमपि अन्तःकरणे वर्तते, अनन्तरम् अद्वैतसाक्षात्कारजनिका या वृत्तिर्वर्तते सापि मनसि अस्ति। तर्हि उभयोः साधर्म्यम् आगतं खलु, परस्परं विरोधित्वमेव नास्ति, समान आश्रयजन्यत्वात्।
तरी अत्र कथं भवितुम् अर्हति इति अत्र प्रश्नः कृतः युक्तः प्रश्नः अयम् ज्ञानस्यापि अन्तःकरणजन्यवृत्तित्वेन ज्ञानमित्युक्ते आत्मज्ञानं तच्च आत्मज्ञानं मनसि अखण्डाकाराकारित अन्तःकरणवृत्तिर्भवति इत्युक्ते श्रवणेन मननेन निधिध्यासनेन ब्रह्म अखण्डमिति कृत्वा ब्रह्मणस्य आकारः वृत्तवपि सैव आकारो भवति यथा पुरोवर्ति घटः घटस्य यः आकारः तद्विषयिण्येव घटविषयिणी वृत्तिरपि किं करोति इत्युक्ते तदाकाराकारिता एव भवति अतः अन्तःकरणजन्यवृत्तित्वेन कर्मत्वा इत्युक्ते कायिकं वाचिकं मानसिकं कर्म त्रिविधम् इत्युक्तम् अद्वैत उत्पादिका अद्वैत साक्षात्कारोत्पादिका या अन्तःकरणवृत्तिः सापि मनसि उत्पद्यते मनसि उत्पद्यते इत्युक्ते मनसा जन्यम् इति जातम् तर्हि अज्ञानमपि मनसा जन्यम् अनन्तरं ज्ञानम् आत्मसाक्षात्कारं प्रति यत् ज्ञानं तदपि मनसा जन्यं चेत् परस्परं विरुद्धस्वभावः कथं भवितुमर्हति कथम् इदं ज्ञानम् अज्ञानं निवर्तयितुं शक्नोति समानाधिकरणादेव उत्पत्तिः वर्तते चेत् परस्परं निवार्यनिवारकभावः कथं भवितुमर्हति इति अत्र प्रश्नः कृतः कर्मत्वात् तत् इत्युक्ते तत् ज्ञानमित्यर्थः तत् ज्ञानं कथम् अज्ञानं नाशयेत् इति चेत् अत्र शृणु उत्तरम् अत्र उच्यते सत्यं वृत्तिः मानसं कर्म सत्यम् इत्युक्ते आक्षेपे अङ्गीकारो नास्ति अपि तु वृत्तिः मानसं कर्म इत्युक्तं खलु पूर्वपक्षिण अथवा प्रश्नकर्त्रा तत्र अङ्गीकारः वर्तते सत्यं वृत्तिः मानसं कर्मैव किन्तु किञ्चित् वैलक्षण्यमस्ति कथं वैलक्षण्यमस्ति इत्युक्ते सा वृत्तिः ज्ञानस्य अज्ञाननिवर्तने रूपग्रहणे नेत्रवत् उपाधिभूता एव इत्युक्ते यथा रूपग्रहणार्थं नेत्रं मध्ये द्वारं भवति अन्यत् सर्वं वस्तुगत्या चक्षुः अचेतनम् अचेतनं सत् कथं रूपाणि गृह्णाति इत्युक्ते तत्र पुनः अस्माभिः व्यापारान्तरं कर्तव्यम् एवमत्रापि किं क्रियते इत्युक्ते सा वृत्तिः ज्ञानस्य अज्ञाननिवर्तने इत्युक्ते सा वृत्तिः ज्ञानस्य इत्युक्ते अखण्डाकाराकारित अन्तःकरणवृत्तिः तस्याः वृत्तेः अज्ञाननिवर्तने एव किं भवति सामर्थ्यं भवति यथा रूपग्रहणे नेत्रवत् रूपग्रहणार्थम् अन्यानि चक्षुः अन्तरेण अन्यानि इन्द्रियाणि तत्र न प्रवर्तन्ते यस्य यत् सामर्थ्यं तत्तत्र प्रवर्तते एवञ्च अत्रापि ज्ञानजनिका या वृत्तिर्वर्तते सा वृत्तिः अज्ञानमेव नाशयति न तु पदार्थान्तरम् यद्यपि समानाधिकरणे जन्यत्वम् अस्ति तथापि निवारणसामर्थ्यं निवारक सामर्थ्यञ्च तत्र वृत्तौ वर्तते तदेव अत्र उच्यते सा वृत्तिः ज्ञानस्य तत्र अपेक्षते चेत् किञ्चित् कोमा स्थापयन्तु मूलपुस्तके कदाचित् स्यादपि सा वृत्तिः ज्ञानस्य अज्ञाननिवर्तने एव कुशला भवति यथा रूपग्रहणे नेत्रम् उपाधिभूता एव उपाधिभूता इत्युक्ते अत्र मध्ये करणभूता इत्यर्थः इदं सम्यक् बुद्धौ स्थापनीयम् उपाधिपदस्य नानार्थाः सन्ति अत्र करणत्वम् अर्थः तथा च अग्रे न स्वयं निवर्तिका अज्ञानं यत् ज्ञानं वर्तते यथा अहं दृष्टान्तं वदामि यथा चक्षुः स्वयं न गच्छति अपि तु तत्र चोदकः कश्चन भवति पूर्वं चेतनः कश्चन भवति अन्यथा इमे आक्षेपाः कदाचित् उद्ग्रन्थेऽपि स्युः तत्र मरणशरीरादपि अथवा मरणशरीरेपि ज्ञानोत्पत्तिप्रसङ्गः यदि एवमेव अचेतनानि इन्द्रियाणि यथेष्टं व्यवहरन्ति चेत् तर्हि अत्रापि यथा नेत्रम् उपाधिभूतं सत् रूपं रूपग्रहणे सामर्थ्यवद् भवति तद्वदत्रापि शोधितान्तःकरणजन्या या वृत्तिः तस्याः वृत्तेः इदमत्र सुष्ठु सामर्थ्यं भवति तद्विरोधिपदार्थं नाशयति तर्हि तद्विरोधिपदार्थः कः ज्ञानस्य इत्युक्ते अज्ञानमेव भवति तर्हि तदिदं ज्ञानम् अज्ञानं नाशयति अत्र अज्ञाननाशने साधनान्तरं न मृग्यम् इत्युक्ते न अन्वेषणीयं भवति तथा च अग्रे ज्ञानं तु निवर्तकं नित्यम् इत्युक्ते नित्यं ज्ञानमस्ति इत्युक्ते आत्मविषयकं ज्ञानं तत् अज्ञानस्य निवर्तकं दृष्टम् तच्च ज्ञानं
स्वरूप ज्ञानम वृत्ति ज्ञानम चेति द्विविधम इत्युक्ते इदं बुद्धौ सम्यक् तत्र स्थापनीयं भवति यत् तद् किं ज्ञानं द्विविधं स्वरूप ज्ञानं वृत्ति ज्ञानं चेति इत्युक्ते किमर्थम् अत्र द्वैविध्यम् अनेन कः लाभः इदं सर्वम् अग्रे ग्रन्थकारः सम्यक् वदति तद्वयं पश्यामः अत्र इदं अत्र द्रष्टव्यं ज्ञानं द्विविधं भवति स्वरूप ज्ञानं अनन्तरं वृत्ति ज्ञानं चेति द्विविधं तत्र तर्हि इदम् अत्र वयं पृच्छामः स्वरूप ज्ञानं कुत्र भवति वृत्ति ज्ञानं कुत्र भवति इति अत्र भवद्भिरेव उत्तरं वक्तुं शक्यते अति सुलभं वृत्ति ज्ञानं कुत्र भवति इत्युक्ते स्वाप्निक अवस्थायां जागृत अवस्थायां च भवति अत एव तत्र अस्माकं कृते नाना पदार्थाः दृश्यन्ते वृत्तिजन्यत्वात् तर्हि स्वरूप ज्ञानं कुत्र भवति इत्युक्ते तत् सुषुप्ति अवस्थायां भवति अत एव तत्र वयं न किञ्चित् पश्यामः पूर्णं ज्ञानं तत्र भवति तच्च स्वरूप ज्ञानं किं करोति सुषुप्ति अवस्थायाम् इत्युक्ते सुषुप्ति अवस्थायां यद् अज्ञानमस्ति तद् अज्ञानं प्रकाशयति वृत्तिज्ञानं किं करोति इत्युक्ते घटपटादिपदार्थान् अवभासयति इति तत्र स्वरूपज्ञाने वृत्तिज्ञाने च अत्र फलवैलक्षण्यं वयमत्र पङ्क्तिं पठामः तत्र सुषुप्तौ अज्ञानप्रकाशकं ज्ञानं स्वरूपज्ञानं सुषुप्तौ अज्ञानं भवति अत एव उत्थितः वदति मया न किञ्चित् ज्ञातमिति भो न किञ्चित् ज्ञातमिति कथं ज्ञातं तत्र इदं स्वरूपज्ञानमस्ति अतः स्वरूपज्ञानं किं करोति अज्ञानम् अवभासयति पुनः अत्र कदाचित् प्रश्नाः स्युः किम् अनवस्थादोषो भवति तस्य अज्ञानस्य कथं ज्ञानं भवति पुनः तत्पूर्वतनस्य ज्ञानस्य ज्ञानं कथं भवति इति एतेषाम् उत्तरं स्वयम् अग्रे ग्रन्थकारः दास्यति इदं मया अत्र सङ्गत्या उक्तम् अत्र अवधानं मास्तु येन च अग्रे पङ्क्तावेव स्वयं ग्रन्थकारः वदति तत्र सुषुप्तौ अज्ञानप्रकाशकं ज्ञानं स्वरूपज्ञानं जागृत्स्वप्नयोः विषयप्रकाशकं वृत्तिज्ञानं जागृत्स्वप्नयोः इत्युक्ते जागृतावस्थायां स्वप्नावस्थायां च पदार्थान् अवभासयति वृत्तिज्ञानं वृत्तिज्ञानम् इत्युक्ते वृत्त्या किं भवति इत्युक्ते ज्ञानं भवति यथा आदित्येन प्रकाश्यमाने कुड्ये अनेकदर्पणादित्यदीप्तयश्च तासां मध्ये मध्ये खादित्यदीप्त्य दीप्तिश्च खादित्यः इत्युक्ते आकाशे विद्यमानः प्रकाशः इत्युक्ते यथा तत्र कुड्यादेः भित्तिर्भवति भित्तौ किं भवति जलसेचनानन्तरं किं भवति इत्युक्ते सूर्यकिरणाः यदि आगच्छन्ति तर्हि तस्य प्रतिफलनं भवति कदाचित् तन्नास्ति चेदपि ईषत् प्रकाशस्तु भवति तत्तु आदित्यस्य आदित्यस्य इत्युक्ते क्षम्यताम् आदित्यस्य न आकाशस्य आकाशस्य तु सर्वदा दिवाकाले इत्युक्ते आकाशः वर्तते इति झटिति अवगन्तुं शक्यते दिवाकाले इति न अपि तु तद्गतप्रकाशाः भवन्ति एव तर्हि कुड्ये अनेककिरणानां तत्र दर्शनमपि भवति तथैव आकाशगतप्रकाशोऽपि भवति इति उभयम् एकस्मिन्नेव भवति यथा तत्र तद्वदत्रापि एकस्मिन्नेव मनसि तत्र स्वरूपज्ञानमपि भवति वृत्तिज्ञानमपि भवति कालभेदेन अवस्थाभेदेन स्वाप्निकावस्थायां जागृतावस्थायां च जागृत्स्वप्नयोः वृत्तिज्ञानं सुषुप्त्यवस्थायां स्वरूपज्ञानम् इति अत्र विवेकः कर्तव्यः तथा च अग्रे यथा आदित्येन तत्र दृष्टान्तः प्रदर्शितः तासां मध्ये मध्ये तत्र दीप्तिः भवति इत्युक्तं तथा जागृत्स्वप्नयोः वृत्तिज्ञानप्रकाशाः इत्युक्ते जागृत्काले स्वप्नकाले च उक्तमेव तत्र वाक्येषु तत् पुनः आगच्छति जागृत्स्वप्नयोः वृत्तिज्ञानप्रकाशाः इत्युक्ते वृत्त्या अथवा वृत्तिज्ञानेन ये ये पदार्थाः प्रकाश्यन्ते ते सर्वेपि अस्याम् अवस्थायाम् अथवा अनयोः अवस्थयोः अत्र भवन्ति इति अत्र विवेकः कर्तव्यः सुषुप्तौ तु स्वरूपज्ञानप्रकाशश्च इति ज्ञेयम् इत्युक्ते सुषुप्त्यवस्थायां किं भवति वृत्तिज्ञानं न भवति सर्व इत्युक्ते अन्तःकरणं तत्र उपरतमस्ति इति कृत्वा सुषुप्त्यवस्थायाम् अन्तःकरणाभावात् ज्ञानप्रसङ्गः च स्वरूपज्ञानं भवति इति कृत्वा अयम् उत्थाय वदति न किञ्चित् अवेदिशं मया न किञ्चित् किं ज्ञातम् इति तर्हि तत्र स्वरूपज्ञानं भवति जागृत्स्वप्नयोः किं भवति वृत्तिज्ञानं भवति इति अनयोः स्वरूपज्ञानवृत्तिज्ञानयोः अत्र अवस्थाभेदेन व्यवस्था कर्तव्या भवति।
तथा च अग्रे। तर्हि अत्र तदुपरि कश्चन प्रश्नः क्रियते, तर्हि जागृत्स्वप्नयोः स्वरूपज्ञानं नास्ति किम् इति। इत्युक्ते वृत्तिज्ञानं सुषुप्तौ न भवति इति अङ्गीक्रियते, किमर्थं नाम अन्तःकरणं तत्र नास्ति। तदुपरि अत्र प्रश्नः क्रियते, स्वरूपज्ञानं भवितुम् अर्हति खलु? स्वरूपज्ञानं केवलं तत्र सुषुप्त्यवस्थायामेव भवेत् इति निर्बन्धो नास्ति। जागृत् स्वाप्निकावस्थायाम् अथवा जागृत् स्वप्नावस्थायोः अवस्थयोः कुतो न इति अत्र प्रश्नः क्रियते। तर्हि जागृत् स्वप्नयोः स्वरूपज्ञानं नास्ति किम् इति चेत् अत्र उच्यते, अत्र संशय एव न कर्तव्यः, स्वरूपज्ञानं तु सर्वदा भवति। कथं पश्यामः, स्वरूपज्ञानं अत्र स्वरूपज्ञानम् इत्युक्ते आत्मसाक्षात्कारार्थं या तत्र यत् ज्ञानम् अपेक्षितं तदित्यर्थः, स्वस्य ज्ञानं, स्वस्य ज्ञानमेव स्वरूपज्ञानं, तदत्र विवक्षितं। स्वरूपज्ञानं सर्वदा सर्वासु अवस्थासु अस्ति, किन्तु अग्रे वृत्तयः सुषुप्तौ न सन्ति अन्तःकरणस्य उपरतत्वादेव। वृत्तयः सर्वाः अपि अन्तःकरणधर्माः, प्रागुक्तम् अस्माभिः दम्भः दर्पः इत्यादि तत्र पञ्चदश वृत्तिभेदाः उक्ताः, ते सर्वेपि वृत्तिभेदाः अन्तःकरणे भवन्ति। अन्तःकरणं सुषुप्त्यवस्थायां सुप्तमस्ति इति कृत्वा तस्याम् अवस्थायां वृत्तिज्ञानं भवितुं नार्हति। ज्ञानं नाम किम् इत्युक्ते आत्मस्वरूपं, स्वस्वरूपज्ञानं अथवा स्वरूपज्ञानम् इति असकृद्वारम् आगतम्। स्वरूपज्ञानं नाम ज्ञानं नाम किम् इत्युक्ते आत्मज्ञानमेव विवक्षितं, तच्च आत्मज्ञानं तिसृषु अवस्थास्वपि अस्त्येव। तदस्याम् अवस्थायां नास्ति इति न कोऽपि निराकर्तुं शक्नोति स्वस्यैव आत्मत्वात्। यः कोऽपि नाहमस्मि इति वदति वा? नास्ति, सर्वोऽपि लोकः अहमस्मि इत्येव वदति। एवञ्च इदं स्वरूपज्ञानं सर्वासु अवस्थास्वपि अस्ति। तत् स्वरूपभूतं ज्ञानं, तर्हि इदमत्र बहुभिः कदाचित् प्रष्टुं शक्यते, तर्हि स्वरूपज्ञानं सर्वासु अवस्थासु अस्ति चेत् जागृदवस्थायां स्वाप्निकावस्थायाञ्च कुतो न भाति? सर्वेषाम् आत्मज्ञानप्रसङ्गः खलु, सर्वेषां कृते आत्मज्ञानं भवेत् खलु इति कदाचित् अत्र शङ्का स्यात्। तत्र उत्तरं वदन्ति, तत् स्वरूपभूतं ज्ञानं वृत्तिषु प्रविश्य अज्ञानं नाशयति। कदा इत्युक्ते श्रवणं मननं निधिध्यासनं सर्वं कर्तव्यं परमेव यदा अन्तःकरणं शुद्धं भवति, परमेव तत् स्वरूपज्ञानं किं करोति? वृत्तिरूपेण रूपान्तरं कृत्वा किं करोति? अज्ञानं नाशयति। इत्युक्ते अज्ञाननाशार्थं वृत्तेः अपेक्षा अस्ति, किन्तु वृत्तौ कथं ज्ञानमागतम् इत्युक्ते तत्पूर्वतनस्वरूपज्ञानात् वृत्तिज्ञाने तत्र किं भवति? सङ्गतिर्भवति। स्वरूपज्ञानं वृत्तिज्ञाने, वृत्तिज्ञानं प्रविश्य वृत्तिज्ञानद्वारा अज्ञानं नाशयति। एवम् अत्र विवेकः कर्तव्यः। तथा च अग्रे किं प्रविश्य अज्ञानं नाशयति? केवला बुद्धिः केवला बुद्धिवृत्तिः अज्ञानं नाशयितुं न इष्टे, न शक्नोति। केवला वृत्तिः इत्युक्ते आत्मज्ञानसहकारो नास्ति, इत्युक्ते कृषिक्षेत्रे तत्र पक्षिविशेषाः आगत्य तत्र धान्यादि नाशं कुर्वन्ति इति कृत्वा जालं तत्र स्थाप्यते, जालम् अथवा जालः स्थाप्यते, दुर्बलाः पक्षिणः तत्र आगत्य जाले बद्धाः भवन्ति, कियद्वा तत्र कियान् वा यत्नः भवतु ते जालं भित्त्वा बहिर्गन्तुं क्षमाः न भवन्ति दुर्बलत्वादेव। तदेव यदि सुवर्णपक्षिः इत्युक्ते गरुडादिपक्षिविशेषाः यदि जाले बद्धाः, तर्हि क्षणे एव जालं भित्त्वा बहिर्गच्छन्ति अथवा जालेन सममेव ते बहिर्गच्छन्ति, किमर्थं? सबलत्वात्। एवम् अत्रापि केवला वृत्तिः दुर्बला भवति, अज्ञानं नाशितुं क्षमा न भवति। आत्मज्ञानसहकृता वृत्तिः किं करोति इत्युक्ते ज्ञानं नाशितुं समर्था भवति इति अत्र ग्रन्थकर्तुः आशयः। तस्मात् आत्मनः अज्ञानमपि आत्माकारवृत्तिप्रविष्टेन स्वरूपज्ञानेनैव विनाश्यं न बुद्धिवृत्त्या। बुद्धिवृत्त्या इत्युक्ते तत्र प्रागुक्तं खलु वृत्तिज्ञानम् इति। केवलया वृत्त्या, बुद्धिः इत्युक्ते इन्द्रियमत्र विवक्षितम्, इन्द्रियजन्यवृत्त्या तु अज्ञाननाशनं भवितुम् अर्हति।
सर्वस्याप्यज्ञानस्य एकमेव तत्र निवारकं भवति तच्च आत्मज्ञान आत्मज्ञानाकाराकारिता अन्तःकरणवृत्तिर्भवति सा वृत्तिः किं करोति इत्युक्ते अज्ञानं नाशयति इत्येव सिद्धान्तः कल्पनीयो भवति तथा च अग्रे पश्यतु अत्र पुनः ग्रन्थकारः परमेकं विषयं वदति न कर्मकोटिसहस्रेणापि विनाश्यम् इदं यद् अज्ञानं कर्मकोटिसहस्रेण इत्युक्ते बहुभिः कर्मभिः मिलित्वापि अज्ञानस्य नाशः तत्र कर्तुं न शक्यः इत्येव चिन्तनं भवितुमेव नार्हति तर्हि एक एव मार्गः स च आत्मसाक्षात्कारमार्गः तं मार्गम् अन्तरेण मार्गान्तरं तत्र न अन्वेषणीयं तथा च अग्रे इदम् एषा पङ्क्तिः सम्यगस्ति न कर्मकोटिसहस्रेणापि बुद्धिवृत्त्या अथवा वृत्तिज्ञानम् अज्ञानं नाशितुं शक्नोति इत्येव अत्र स्थापनीयं तथा च अग्रे यथा तत्र पुनः दृष्टान्तः दीयते यथा सत्कर्मैव पापकर्म नाशयति इत्युक्ते उचितानि कर्माणि साधुकर्माणि निन्दितकर्मजन्यं यत् फलं भवति तद् नाशयति एवं वृत्तिज्ञानमेव अज्ञानं नाशयति वृत्तिज्ञानम् इत्युक्ते आत्माकाराकारिता अन्तःकरणवृत्तिः इत्युक्ते आत्मसाक्षात्कारजनिका अखण्डाकाराकारिता अन्तःकरणवृत्तिः तया एव नाशो भवति यथा पुनः दृष्टान्तः दीयते यथा माणिक्यं शिलारूपमपि प्रकाशयुक्तत्वेन रत्नदीपम् इति व्यवक्रियते अत्यन्तं सम्यगस्ति इत्युक्ते अत्यन्तं शुभ्रं स्फटिकं वर्तते तत् तस्य यद्यपि प्रकाशकत्वम् इति तत्र कार्यं न किन्तु वयं वदामः खलु भो रत्नदीपमिव इति तत्र वयं यद्यपि गौणव्यवहारः किन्तु गौणव्यवहारस्तु क्रियते तस्मिन् किमर्थम् इत्युक्ते सामर्थ्यतुल्यता अस्ति एवम् अत्र दृष्टान्तद्वयम् अत्यन्तम् उचितमस्ति रत्नदीपम् इति व्यवक्रियते एवं वृत्तिज्ञानस्यापि मनोवृत्तिरूपत्वेपि इत्युक्ते आत्मसाक्षात् अखण्डाकाराकारित अन्तःकरणवृत्तिः या वर्तते सा मनसि विद्यते चेदपि मनसः वृत्तित्वेपि अग्रे पश्यत स्वप्रविष्ट स्वरूपज्ञानयुक्तत्वात् इत्युक्ते स्वप्न सुषुप्त्यवस्थायां यत् स्वरूपज्ञानं भवति इत्युक्तम् इत्युक्ते गृह्यते इति सर्वासवस्थास्वपि स्वरूपज्ञानमस्ति तादृशस्वरूपज्ञानसहकृतवृत्तिज्ञानेन किं भवति अज्ञानस्य नाशः भवितुमर्हति इति कृत्वा मनोवृत्तिजन्यत्वेपि गौणः व्यवहारः यथा सिंहोमाणवकः अथवा स्फटिकस्य रत्नप्रभा इव इति अथवा रत्नदीपमिति तद्वदत्रापि तस्यापि तस्याः अपि अन्तःकरणवृत्तेः ज्ञानम् इति व्यवहारः गौणः यद्यपि अन्तःकरणजन्यत्वात् तत्र न वक्तव्यं तथापि गौणः तत्र भवितुमर्हति प्रकरणग्रन्थ पठितॄणाम् अयं दृष्टान्तः अथवा अयं सिद्धान्तः अत्यन्तं परिचितः यथा तत्र अयः पिण्डो दहति वस्तुवत् अयः पिण्डो न दहति अग्निसंयुक्तः पिण्डः दहति इति लोके व्यवहारः तद्वदत्रापि पुनः इदं मया उच्यते केवल अन्तःकरणवृत्तिः अज्ञाननाशनक्षमा न भवति सा एव वृत्तिः यदा आत्मसाक्षात्कारसहिता भवति तर्हि तत्काले तत्काले आत्मसाक्षात्कारसहित अन्तःकरणवृत्तिः किं करोति इत्युक्ते अज्ञाननाशनसमर्थवती अत्र भवति इति अत्र बुद्धौ स्थापनीयम् इति व्यवहारो गौणः न कर्मे इति व्यवहारः न कर्मेति व्यवहारः न कर्मेति इत्युक्ते कर्मण आत्मज्ञान नाशनसामर्थ्यं तत्र नास्ति इति अत्र सिद्धान्तः उपस्थापितः एवञ्च कर्मकोटिसहस्रेणापि अज्ञानस्य नाशः भवितुम् अर्हति अपि तु वृत्तिज्ञानेन केवलेनैव अज्ञानस्य नाशः भवितुमर्हति इति अत्र सिद्धान्तः उपस्थापितः तस्यैव अग्रे उपसंहारः क्रियते तस्यैव यथा तृणादिदाहकत्वेन तेन विरोधः तथा स्वरूप अत्र इदमपि वक्तव्यम् इत्युक्ते व्यवहारो गौणः न कर्मेति व्यवहारः इति पर्यन्तं स्थापितं कर्मणा कर्मणः अज्ञाननाशनसामर्थ्यं नास्ति इति तत्र निवारितं तथा च अग्रे ननु सुषुप्तौ स्वरूपज्ञानस्य
अज्ञान प्रकाशकत्वेन विरोधाभावात् कथं ज्ञानं अज्ञानं नाशयेत्। अत्र पुनः प्रश्न क्रियते, पश्यतु स्वरूप भवता ग्रंथकारेणैव उक्तं, स्वरूप ज्ञानं कुत्र भवति इत्युक्ते वस्तुगत्या सर्वासु अवस्थासु अस्ति चेदपि सुषुप्त्यवस्थायां स्फुटं तत्र भवति इति। तर्हि तस्यामेव अवस्थायाम् अज्ञानमप्यस्ति, तर्हि एकस्यामेव अवस्थायां ज्ञानञ्च ज्ञानम् अज्ञानञ्च उभेपि अत्र वर्तेते। तर्हि तत् तदवस्थायां ज्ञानं कथम् अज्ञानं नाशयति, समानावस्थायां स्तः खलु द्वावपि इति अत्र प्रश्नः कृतः। सुषुप्तौ स्वप्न सुषुप्त्यवस्थायां स्वरूपज्ञानस्य, स्वरूपज्ञानस्य इत्युक्ते मया प्रागुक्तं ज्ञानं द्विविधं, स्वरूपज्ञानं वृत्तिज्ञानं चेति। तत्र स्वरूपज्ञानस्य अज्ञानप्रकाशकत्वेन, सुषुप्त्यवस्थायाम् अज्ञानं प्रकाशयति स्वरूपज्ञानं, अत एव उत्थितः वदति मया न किञ्चित् ज्ञातं, न किञ्चित् ज्ञातमिति कथं ज्ञातं, स्वरूपज्ञानस्य तत्र सत्त्वात्। तर्हि स्वरूपज्ञानम् अज्ञानप्रकाशकत्वेन विरोधाभावात्, विरोधो नास्ति, यदि विरोधः स्यात् तर्हि स्वरूपज्ञानम् अज्ञानं कथं प्रकाशयति, कदापि प्रकाशः अन्धकारं प्रकाशयति वा, नास्ति। तर्हि अत्र तु किमस्ति, एकस्य अवस्थायां ज्ञानं ज्ञानम् अज्ञानम् उभयमपि वर्तते, विरोधाभावात् कथं ज्ञानम् अज्ञानं नाशयेत् इति चेत् अत्र उच्यते स्वरूपज्ञानस्य अज्ञानेन विरोधाभावेपि, वस्तुगत्या एकस्याम् अवस्थायाम् उभयम् अस्ति चेदपि वृत्तिज्ञानस्य अज्ञानेन विरोधो अस्ति। इत्युक्ते वृत्तिज्ञानं तु अस्ति खलु, जाग्रत्स्वप्नयोः वृत्तिज्ञानं भवति, सुषुप्त्यवस्थायां स्वरूपज्ञानं भवति। यद्यपि स्वरूपज्ञानस्य अज्ञानेन सह कोऽपि विरोधो नास्ति चेदपि जाग्रत्स्वप्नयोः एका तत्र भवति वृत्तिः, तया तु विरोधस्तु अस्ति। तर्हि तत्र विरोधो अस्ति इति कृत्वा किं विरोधाभावेपि इदं स्वरूपज्ञानं तत्र अज्ञानं नाशयितुं शक्नोति इत्येव व्यवस्था कल्पनीया। इदं तु मया आपाततया उक्तं, पन्तु यथा अस्ति तद्वयं तद्वत् अत्र पश्यामः। स्वरूपज्ञानस्य अज्ञानेन विरोधाभावेपि वृत्तिज्ञानस्य अज्ञानेन विरोधो अस्ति अवश्यम्। वृत्तिज्ञानस्य इत्युक्ते अखण्डाकाराकारित अन्तःकरणवृत्तेः, अज्ञानस्य च मिथः विरोधः, अखण्डाकाराकारित अन्तःकरणवृत्तिः ज्ञानं प्रददाति, तस्यामेव अवस्थायाम् अज्ञानं कथं भवितुम् अर्हति। तर्हि वृत्तिज्ञानस्य अज्ञानस्य च मध्ये बहु वैपरीत्यम् इति कृत्वा स्वरूपज्ञानेन सह अज्ञानस्य कोऽपि विरोधः नास्ति चेदपि वृत्तिज्ञानेन तु विरोधस्तु भवति इति कृत्वा परम्परासम्बन्धेन विरोधं प्रकल्प्य किं कुर्मः इत्युक्ते अज्ञाननाशनसामर्थ्यं स्वरूपज्ञाने अस्ति इति व्यवस्थाम् अत्र कुर्मः। कथं पश्यामः, वृत्तौ प्रविष्टस्यापि ज्ञानस्य स्वरूपज्ञानत्वात्, वृत्तिज्ञाने अखण्डाकाराकारित अन्तःकरणवृत्तिर्वर्तते, सा वृत्ति स्वरूपज्ञानात् इति कृत्वा तस्य ज्ञानस्य स्वरूपज्ञानत्वात्, तत्र स्वरूपज्ञानत्वादित्युक्ते स्वरूपज्ञानजन्यत्वादिति तत्र लेखनीयं भवति। एवञ्च स्वरूपज्ञानत्वात् कथम् अज्ञानेन विरोधः, पुनः अत्र प्रश्नः क्रियते, प्रश्नः इत्युक्ते पूर्वतनप्रश्नस्यैव अनुकरणं। तर्हि अत्र कः प्रश्नः इत्युक्ते स्वरूपज्ञानमेव वृत्तिज्ञाने अस्ति, तर्हि वृत्तिज्ञानेपि स्वरूपज्ञानम् अस्ति इति कृत्वा, पुनः उक्तमेव कदाचित् विलोमक्रमेण उक्तं, स्वरूपज्ञानं वृत्तिज्ञाने अस्ति, वृत्तिज्ञाने स्वरूपज्ञानम् अस्ति इति कृत्वा तस्यामेव अवस्थायाम् अज्ञानमपि अस्ति इति कृत्वा विरोधः किमर्थः? ग्रन्थकारेणैव उक्तं, सिद्धान्तेना एव उक्तं, सर्वास्वपि अवस्थासु तिसृषु अवस्थास्वपि स्वरूपज्ञानं तुल्यं, तर्हि तस्यामेव अवस्थायाम् अज्ञानमस्ति चेत् कथं विरोधः भवितुमर्हति इति अत्र तदुपरि प्रश्नः। इति चेत् अत्र लोके उच्यते, अयं दृष्टान्तः बहु समीचीनः अस्ति, लोके त्रिणादेः प्रकाशकत्वेन आदित्यकिरणस्य तेन विरोधः भावेत्, इत्युक्ते तृणस्य ज्ञानम् अपेक्षितम् इत्युक्ते यदि सूर्यप्रकाशः वर्तते तर्हि वेगेन ज्ञानं भवितुम् अर्हति। प्रकाशक अत्र तु तृणस्य आदित्यप्रकाशस्य कोऽपि विरोधो नास्ति चेदपि
सूर्यकान्तमणिप्रविष्टस्य अथवा सूर्यकान्तप्रविष्टस्य तस्यैव प्रकाशस्य तृणदाहकत्वेन विरोधः भवति। इत्युक्ते मध्ये उपाधिरूपेण मध्ये किञ्चित् भवति तृणप्रकाशयोर्मध्ये। यदि सूर्यकान्तमणिः स्थाप्यते तर्हि प्रकाशादागतः किरणः किं करोति, तत्र अवश्यं तृणानि दाहयति। सूर्यकान्तस्य अभावे यद्यपि तृणप्रकाशयोः कोऽपि विरोधो नास्ति, तथापि मध्ये सूर्यकान्तमणिः यदि अस्ति तर्हि स एव किरणविशेषः तृणानि दाहयति इति दृष्टान्तः। दृष्टान्ते कथं समन्वयः इत्युक्ते अत्र प्रकाशस्थाने आत्मज्ञानम् इत्युक्ते स्वरूपज्ञानम् अस्ति, तृणस्थाने अज्ञानम् अस्ति। वस्तुगत्या पश्यामश्चेत् स्वरूपज्ञानं सुषुप्त्यवस्थायाम् अज्ञानं प्रकाशयति, तदेव मध्ये सूर्यकान्तमणि स्थाने तत्र वृत्तिज्ञानम् अस्ति। तर्हि स्वरूपज्ञानं वृत्तिज्ञानद्वारा यदा अज्ञानं प्रविशते अज्ञानस्य नाशो भवति, यथा स एव आदित्यकिरणः तृणानि दाहयति तद्वदत्र किम् अन्वयः कर्तव्यः। तस्यैव यथा तृणादिदाहकत्वेन तेन विरोधः, सूर्यकान्तमणेः अभावे कोऽपि विरोधो नासीत् किन्तु सूर्यकान्तमणिसत्त्वे विरोधस्तु अस्ति, अत्यन्तं वैरुध्यं भवति। एवमेव स्वरूपज्ञानस्य केवलस्य अज्ञानेन विरोधाभावेऽपि सुषुप्त्यवस्थायाम् उभावपि सहोदरौ चेदपि वृत्तिप्रविष्टस्य तस्य तस्यैव स्वरूपज्ञानस्य वृत्तिद्वारा, वृत्तिः अत्र अखण्डाकारा वृत्तिः, तद्वारा यदा अज्ञानं प्रविशति तर्हि अज्ञानस्य नाशः सिद्धः, तस्य अज्ञानेन विरोधस्तु भवति। एवञ्च स्वरूप एवञ्च किम् इत्युक्ते स्वरूपज्ञानं तिसृषु अवस्थासु किं तुल्यं चेदपि वृत्तिज्ञानसहकृतं स्वरूपज्ञानं किं करो अद क्षम्यतां स्वरूपज्ञानसहकृतवृत्तिज्ञानम् अज्ञानं नाशयति। केवला वृत्तिः, केवला अन्तःकरणवृत्तिः अज्ञानं नाशितुं न क्षमा भवितुमर्हति, न क्षमा। एवञ्च अत्र सिद्धान्तः कर्तव्यः। इदानीम् अत्र यथा मया प्रागेकः प्रश्नः कृतः इत्युक्ते अखण्डाकारा वृत्तिः इत्युक्ते आत्मविषयिणी वृत्तिः आत्मज्ञानं जनयति इत्युक्ते आत्मज्ञानं प्लस् अन्तःकरणवृत्तेः इत्युक्ते अखण्डाकारवृत्तेः उभयोः सत्त्वम् आगतं खलु। ज्ञानमपि अस्ति, अनन्तरं तेन ज्ञानेन यः साक्षात्कारः उत्पन्नः सोऽप्यस्ति, तर्हि अद्वैतं कथं भवितुमर्हति? सर्वदा अखण्डाकारा वृत्तिः अद्वैतज्ञानं ददाति, अद्वैतज्ञानं यदा जनयति तदानीं तस्यापि सत्त्वमस्ति खलु। यदि तस्यापि सत्त्वमस्ति तर्हि द्वैतमागतं खलु, अद्वैतं कथं भवितुमर्हति इति अत्र पुनः प्रश्नः क्रियते। इत्युक्ते खण्डाकारवृत्तेः कियत्पर्यन्तं स्थितिः इति अत्र ग्रन्थकर्ता विवक्षुरस्ति इति कृत्वा विवक्षति इति कृत्वा तदुपरि एव अत्र अयं प्रश्नः क्रियते। पश्यतु अत्र वाक्यं, ननु वृत्तिज्ञानेन अज्ञानतत्कार्यनाशेऽपि, इत्युक्ते स्व आत्मज्ञानसहकृत अन्तःकरणवृत्तिः अज्ञानं नाशयति सम्यक्। तादृशकार्यनाशे अङ्गीकृतेऽपि वृत्तेः तत्प्रविष्टज्ञानस्यापि विद्यमानत्वात्, वृत्तेः इत्युक्ते अखण्डाकारवृत्तेः तत्प्रविष्टज्ञानस्य इत्युक्ते तत्प्रविष्टं स्वरूपज्ञानम् इत्युक्ते अखण्डाकारवृत्तिं जनयति यत् आत्मज्ञानं तत् तस्यापि विद्यमानत्वात् कथम् अद्वैतं सिद्ध्येत्? अखण्डाकारा वृत्तिरप्यस्ति आत्मज्ञानञ्च वर्तते, तर्हि अद्वैतं कथं जातं? द्वैतं खलु अत्र आगतं, वृत्तिरप्यस्ति ज्ञान पुनः पुनः उच्यते, कदाचित् अत्र संशयो भवति विकल्पाः भवन्ति इति कृत्वा कदाचित् पुनः पुनः उच्यते, ज्ञानजनिका वृत्तिरप्यस्ति ज्ञानञ्च वर्तते, उभयोः सत्त्वे अद्वैतं कथं भवितुमर्हति इति अत्र प्रश्नः। तत्र एवं समाधानं दीयते, तत्र प्रसिद्धः दृष्टान्तः न्यायः कतकरजोन्यायः इति। कतकरजोन्यायेन इत्युक्ते रजः नाम कणः इत्यर्थः, कतकरजः इत्युक्ते जलं क्वचित् कूपे वा अथवा तत्र टेङ्क् मध्ये वा यत्र क्वापि अत्यन्तम् अशुद्धमस्ति चेत् तदुपरि कतकरजः तत्र स्थाप्यते, इत्युक्ते कतकचूर्णानि स्थाप्यन्ते,
कतकचूर्णं किं करोति जलं प्रविशति जलं निर्मलं करोति स्वयं च नश्यति तत्रैव यथा एवम् अत्र अथवा यदि उचितः दृष्टान्तः अपेक्षते शर्करा दृष्टान्तः शर्करा तत्र जलं प्रविशति जले तत्र मधुरताम् आनयति अनन्तरं स्वयं तत्र जले लीनं गच्छति तद्वदत्र अन्तःकरणवृत्तिरपि अन्तःकरणवृत्तिः ज्ञानं जनयति स्वयं च तत्र लीनो लीना भवति पुनः तस्याः वृत्तेः स्थानान्तरं नास्ति पश्यामः अत्र पङ्क्तिम् इति चेत् तत्र उत्तरमेवं दीयते समाधानमेवं दीयते कतकरजोन्यायेन कतकरजदृष्टान्तः मया उक्तः अस्ति न्यायः अत्र प्रकृते युक्तिः अथवा दृष्टान्तः इत्यनयोः अर्थयोः अत्र स्वीकारः भवितुमर्हति कतकरजोन्यायेन वृत्तिज्ञानमपि अज्ञानं तत्कार्यं च निवर्त्य निवर्तनं कथमित्युक्ते निःशेषं प्रविलाप्य इत्यर्थः समूलं विनश्य इत्यर्थः निवर्त्य स्वमपि स्वयमेव निवर्तये इत्युक्ते अन्तःकरणवृत्तिः अखण्डाकाराकारित अन्तःकरणवृत्तिः आत्मज्ञानं जनयति आत्मज्ञानेव लीना भवति पुनः तस्याः पृथक् स्थानं नास्ति यदि पृथक् स्थानम् अङ्गीक्रियते तर्हि अद्वैतश्रुतेः तत्र क्लेशो भवति अद्वैतश्रुतयः अत्र पीड्येरम् इत्यादिवाक्यान्यपि भगवत्पादैः अत्र सूचितानि सन्ति तथा च अत्र वृत्तिनाशे सति वृत्तौ प्रतिबिम्बितं ज्ञानमपि बिम्बभूतं स्वरूपज्ञानमेव अधिगच्छति अत्यन्तं सुलभं बिम्बप्रतिबिम्बपदम् अत्र परिचितमस्ति यथा घटे जलं संस्थाप्य तत्र वयं चन्द्रमसः प्रतिबिम्बं पश्यामः जलं घटञ्च नष्टं चेत् प्रतिबिम्बोऽपि बिम्बेन सह लीनो भवति तद्वदत्रापि तद्वदत्र किम् इत्युक्ते ज्ञानमपि बिम्बभूतम् अत्र बिम्बस्थले ज्ञानं प्रतिबिम्बस्थले किं वृत्तिः तर्हि किं करोति प्रतिबिम्बं किं करोति इत्युक्ते बिम्बे एकीभवति यथा कतकरज दृष्टान्तः कतकरजः रजन्यायः बिम्बभूतं स्वरूपज्ञानमेव अधिगच्छति वृत्तिज्ञानम् अन्ततो गत्वा स्वरूपज्ञानेव लीनतां गच्छति एवं ततः अद्वैतम् आत्मस्वरूपमेव अवशिष्यते एवं ज्ञानेनैव अज्ञानस्य विनाशः एवकारः अन्यानि सर्वाणि साधनानि व्यावर्तयति अतः अद्वैतं तावदेव तिष्ठति अन्यत् तद् विपरीतं किमपि तत्र न तिष्ठति इत्येव विवेकः कर्तव्यः इतः परम् उपसंहारः क्रियते एवं भूतं ज्ञानम् इदं बहु सुलभमस्ति पठनवेलायामेव कदाचित् भवद्भिः अवगन्तुं शक्यते एवं भूतं ज्ञानम् एवं भूतं ज्ञानम् इत्युक्ते स्वरूपज्ञानसहकृतवृत्तिज्ञानम् इत्यर्थः तादृशं ज्ञानम् आत्मविचारेण एव आगच्छति इदं ज्ञानं वृत्तौ आत्मा इति विषयः कथं भवितुमर्हति घटदर्शनेन घटविषयिणी अन्तःकरणवृत्तिरुत्पद्यते अत्र आत्मविषयिणी वृत्तिः अस्ति इत्युक्ते आत्मज्ञानं कथं भवति आत्मनः विषये कथं ज्ञायते इत्युक्ते आत्मविचारणेनैव किं भवति वृत्तौ आत्मा इति विषयः भवितुमर्हति न तु कर्मभिः न योगेन न उपासनया इत्युक्ते उपासनया अन्तःकरण आत्मविषयिणी वृत्तिः उत्पत्तुं न शक्नोति योगेन इत्युक्ते योगसाधनेन इत्यर्थः योगसाधनेनापि आत्मविषयिणी वृत्तिः उत्पत्तुं न शक्नोति नापि कर्मकोटिसहस्रेण आत्मविषयिणी अन्तःकरणवृत्तिः उत्पत्तुं शक्नोति इतः परम् अग्रे इति कृत्वा तत्र सिद्धान्तः क्रियते ज्ञानम् इत्युक्ते आत्मज्ञानम् इत्यर्थः आत्मज्ञानं वस्तुतन्त्रम् इदम् अत्र पारिभाषिकं पदं सर्वैः अत्र अवधेयं भवति ज्ञानं वस्तुतन्त्रं वस्तुतन्त्रम् इत्युक्ते किं यथावद्वर्तते तथैव स्वीकर्तव्यं तदुपरि परिष्कारः कर्तुं न शक्यते पश्यतः ज्ञानं वस्तुतन्त्रम् अत एव कर्तुम् अकर्तुम् अन्यथा कर्तुम् अशक्यम् एषा पङ्क्तिः प्रायः बहूनाम् अत्र परिचिता अस्ति ब्रह्मसूत्रपठितॄणाम् एषा पङ्क्तिः अतिपरिचिता भवति भगवत्पादानाम् एषा पङ्क्तिरस्ति एषा पङ्क्तिः इत्युक्ते एतत् सदृशी तत्र पङ्क्तिरस्ति वस्तुतन्त्रम् इत्युक्ते
तदुपरि अस्माभिः परिष्कारः कर्तुं न शक्यते यथावद् वर्तते तद्वत् स्वीकर्तव्यं तदुपरि आत्मज्ञानं कर्तुं अकर्तुं अन्यथा कर्तुं विपरीतं कर्तुं विपरीतं अन्यथा इति यद्यपि अर्थसाधर्म्यमस्ति चेदपि ईषदिव वैलक्षण्यमसि तदत्र मास्तु विस्तृतं भवति कर्तुं अकर्तुं अन्यथा कर्तुं च वस्तुतन्त्रं यदस्ति तद् भवितुं नार्हति वस्तुतन्त्रं इत्युक्ते पदस्य यथावद् विद्यते वस्तुतन्त्रं अत्र तन्त्रमित्यनेन पुनः युक्तिर्वा अथवा प्रयोजकं वा इति न चिन्तनीयं यथावत् विद्यते तद्वत् स्वीकारः वस्तुतन्त्रं यथा आत्मज्ञानं आत्मज्ञानं कर्तुम् अकर्तुम् अन्यथा कर्तुं परिष्कर्तुम् आत्मज्ञानं न शक्यते उपासना योगश्च पुरुषतन्त्रम् इत्युक्ते उपासनां कश्चन कर्तुं शक्नोति कश्चन न कर्तुमपि शक्नोति कश्चन कदाचित् विपरीतमपि कर्तुं शक्नुयात् इति कृत्वा पुरुषतन्त्रत्वं यत्र यत्र वर्तते तैः पुरुषतन्त्रैः वस्तुतन्त्रं प्राप्तुं न शक्यते वस्तुतन्त्रम् इत्युक्ते ब्रह्म पुरुषतन्त्रम् इत्युक्ते कर्म योगः कर्मयोगः इति अर्थः कर्म अनन्तरं योगः अनन्तरम् उपासनम् अत्र सर्वत्रापि पुरुषः अधीनो भवति ब्रह्मणि पुरुषेण परिष्कारः कर्तुं न शक्यते इति अत्र विवक्षितम् उपासना योगश्च पुरुषतन्त्रत्वात् कर्तुम् अकर्तुम् अन्यथा कर्तुं शक्यौ अत्र किञ्चित् वक्तुं शक्यते किन्तु ईषद् समयः न्यूनः अस्ति इति कृत्वा अत्र बहु विस्तरः कर्तुं न शक्यते तथापि भाष्ये एकः दृष्टान्तः अस्ति तद् मया उक्त्वा अत्र अग्रे गम्यते यथा तत्र भगवत्पादाः वदन्ति कश्चन ग्रामः गन्तव्यः कथं गन्तव्यः इति चेत् पुरुषाधीनं कश्चन पद्भ्यां गच्छति कश्चन अश्वेन गच्छति कश्चन अन्येन यानेन गच्छति कश्चन नैव गच्छति तत्सर्वं पुरुषाधीनं भवति कर्मस्वपि अयमेव दृष्टान्तः अस्ति तदुच्यते चेत् कदाचित् विलम्बो भवति कर्म योगः उपासना सर्वं पुरुषतन्त्रमिति कृत्वा पुरुषतन्त्रेण इदं बुद्धौ स्थापनीयं पुरुषतन्त्रेण वस्तुतन्त्रं न कदापि उपलभ्यते परस्परं महान् विरोधः इति कृत्वा पुरुषतन्त्रस्य वस्तुतन्त्रस्य पुरुषतन्त्रस्य च मध्ये किं वैलक्षण्यम् इत्यत्र उक्तम् ताभ्याम् इत्युक्ते योग उपासनाभ्याम् इत्यर्थः ताभ्यां चित्तैकाग्र्यम् अणिमादि अष्टैश्वर्यञ्च साध्यते कदाचित् सम्यक् योगः क्रियते हठयोगादिकं क्रियते अणिमादि अष्टैश्वर्यलाभः स्यात् कदाचित् किं चित्तस्य एकाग्रता अपि स्यात् किन्तु किम् आत्मज्ञानं तु नोत्पद्यते पश्यत न तु ज्ञानं योगेन कर्मणा उपासनया वा आत्मज्ञानं सर्वथा नोपलभ्यते आत्मज्ञानार्थं यत् या भूमिरपेक्षते सा भूमिः सम्पादयितुं शक्या न तु साक्षात् हेतुत्वम् उपासनायोगौ मनोव्यापाररूपत्वात् क्रियात्मको मया उक्तं पुरुषतन्त्रम् इति सर्वैः उपासना क्रियते वा सर्वैः योगः क्रियते वा सर्वैः कर्म क्रियते वा इत्युक्ते नास्ति तत्सर्वं पुरुषाधीनं भवति कर्तुम् अकर्तुम् अन्यथा कर्तुं यथा कथञ्चित् कर्तुम् अत्र अधिकारः अस्ति न वस्तुतन्त्रौ योगोपासने न अथवा उपासनायोगौ न वस्तुतन्त्रौ योगोपासने न वस्तुतन्त्रौ तस्मात् वस्तुतन्त्रं ज्ञानं कर्मणा न आयाति इदं मया प्रागुक्तं कदापि पुरुषतन्त्रेण वस्तुतन्त्रं प्राप्तुं न शक्यते एवञ्च ज्ञानं कर्मणा न आयाति किन्तु विचारणैव साध्यं विचारणा इत्युक्ते आत्मविचारणा इत्यर्थः आत्मविचारेण एव ज्ञानं भवितुम् अर्हति न तु कर्मणा नापि योगेन नापि उपासनया इति अत्र वेदान्तसिद्धान्तस्थापनीयः तत्र इतोपि एकः दृष्टान्तः दीयते तं दृष्टान्तं पठित्वा अद्य समापयामः सालिग्रामः यथा लोके उपलभ्यते सालिग्रामः रत्नं सुवर्णम् इत्यादौ अथवा इत्यादि स्थले वस्तुनिर्णयः वस्तुनिर्णयः इत्युक्ते वस्तुगत्या इदं रजतमेव वा वस्तुगत्या इदं सुवर्णं वा इति परीक्षणार्थम् अथवा तत्र निर्णयः लक्षणपरीक्षाभ्याम् इत्युक्ते निघर्षणेन अथवा अन्येन साधनेन कर्तव्यो भवति तदानीमेव वस्तुगत्या रजतज्ञानं सुवर्णज्ञानं स्फटिकज्ञानं भवति न तु स्नानसन्ध्यावन्दनप्राणायामादिना
तत्र सुवर्णादि किं पदार्थानां सत्यत्वं ज्ञातव्यं चेत् तत्र यदपेक्षितं तदेव कर्तव्यं न तु तद्विरुद्धम् इति वक्तुं वयं दृष्टान्तः आगतः। स्नान आचमन संध्यावंदन प्राणायामादिना सुवर्णादीनां सत्यत्वं यथा न ज्ञायते अपि तु सुवर्णादीनां ज्ञानं वस्तुनिर्णयः निघर्षणादि उचितया क्रियया एव भवति। तद्वत्रापि पश्यतः किं कस्यापि साध्यः इति निर्णयः दृष्टान्तः एवम् आत्मज्ञानमपि आत्मविचारं विना उपासनादिभिः साधयितुं शक्यते। एवं तदेकपरः भवति तस्मै किं फलमित्यपि वक्तव्यं। फलं यदि नोच्यते तर्हि बहूनां सर्वेषां प्रवृत्तिर्न भवति। अतः फलञ्च अत्र उच्यते। तदेकपरः इत्युक्ते श्रवणमननिदिध्यासनेकपरः सः अस्मिन्नेव जन्मनि संसारबन्धात् विमुक्तः। अतिसुलभानि पदानि सन्ति। संसारबन्धात् विमुक्तः सन् जीवन्मुक्तिं विदेहमुक्तिञ्च प्राप्नोति। जीवन्मुक्तिः विदेहमुक्तिः इत्युक्ते विदेहमुक्तिः इत्युक्ते देहेन सह मोक्षः। देहोऽपि नश्यति मोक्षश्च प्राप्यते। अत्र किं जीवन्मुक्तिः इत्युक्ते शरीरं तिष्ठति अयं मुक्तो भवति। जीवन्मुक्तिं विदेहमुक्तिञ्च प्राप्नोति इति सकलवेदान्ताः घोषयन्ति। सकलवेदान्ताः इत्युक्ते सर्वाः उपनिषदः इत्यर्थः। सर्वाः अपि उपनिषदः इमम् अर्थं घोषयन्ति। एवं मया उक्तं हे पुत्र त्वं विश्वासेन गृहीत्वा। मया उक्तम् इत्युक्ते गुरुणा उक्तं। तत्र या गुरुणा उक्तानि यानि यानि साधनानि सन्ति तानि उपादाय त्वं विश्वासेन गृहीत्वा इत्युक्ते उपादाय स्वीकृत्य इत्यर्थः चिन्मात्रेण तिष्ठ। चिन्मात्रेण तिष्ठ इत्युक्ते आत्मज्ञानेकपरो भव इत्यर्थः। न तु कदाचिदपि कर्तृत्वादिरूपेण तिष्ठ। कर्तृत्वादि कर्मसहितेन मा तिष्ठतु अपि तु आत्मज्ञानपरो भूत्वा आत्मैकत्वमेव पश्यतु। न तु तस्य नानात्वं नापि तस्य कर्तृत्वम् इत्यादि। अत्र प्राप्त्युपायः कः इत्युक्ते अवश्यं वेदान्तविचारः। न कर्म नापि योगः नापि उपासना इति आदौ तत्र पञ्चदश क्षम्यतां षोडश वृत्तिभेदाः अनन्तरं तत्र अविवेकः कारणम् अभिमानः कारणम् अविवेकः तस्यापि कारणं तस्याप्यज्ञानं कारणं तादृश अज्ञाननिवर्तनद्वारा ब्रह्मात्मना एव संस्थितिः इत्येव अन्ततो गत्वा सर्वेषां यथा नदीनां सागरो गतिः इत्युच्यते सर्वेषां प्रकरणग्रन्थानां तत्रैव तात्पर्यम्। एवम् अस्यापि प्रकरणग्रन्थस्य तत्र तात्पर्यं सर्वाणि वर्णकानि प्रकारान्तरेण प्रकारान्तरेण समानम् अर्थं बोधयन्ति। अत्रैव वेदान्तनिश्चयः अयमेव वेदान्त अभ्युच्चयः इत्युक्त्वा षष्ठं वर्णकम् अत्र समापयामः।